ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे बन्धञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः शिवाचरव्या यातवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः यामिषं गिरिशन्तहस्तेऽभिवर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसि पुरुषं जगतो शिवेन वशसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणबुत बभ्रुस्सु मङ्गलः एचेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं खेडयीमहे असौ यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तनीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां याश्च ते हस्तैषवपराता भगवो वपाम् अवतत्यदनुस्त्वगुं सहस्राक्षसिते शुधे निशीर्यशिल्यानां मुखा शिवो नः सुमना भव विध्यं धनुक्कपद्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निसङ्गतिः या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो येतिरस्मान् वृणक्तु विश्वतः अथो यशुदिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमवुच्छैर्घोषाय क्रन्धयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्घिने स्तेनानां पतये नमो नमो निषङ्घिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो
नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृकाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमोऽस्य मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो नम विष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमध्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयश्चद्यो विषुर्यद्भ्यश्च वो नमो नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यस्यानेभ्यश्च वो नमो नमः स्ववद्यो जग्रद्भ्यश्च वो नमो नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो नमः सवाभ्यः सवापदिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपदिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उग्नाभ्यस्तृगुंहरेभ्यश्च वो नमो नमो गृस्सेभ्यो गृस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्ठाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्वने च नमो अग्र्याय च प्रथमाय च नम आशवेशाजिराय च नमः शीघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुसेनाय च सुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरूधिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निषङ्घिने शेषुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्थरणाय च नमः आतार्याय च लाध्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिन्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च
नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसद्ध्याय च नमोपगुरमानाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते धरिध्रन्नेललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चन ममतु या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे इमागुं रुद्राय तवसे कबद्धिने क्षयद्वीराय प्रबरामहे मतिं यधानस्य मसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनोमयस्कृधिक्षयद्वीराय नमसा विधेमते यश्चञ्चयोश्च मनुराय जेपिता तदस्यामतौ रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधेप्यतरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आराध्ये घोघ्नमुतपूरुषघ्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिच देवब्रूह्यथा च नः शर्म यच्चद्विवरः स्तुहि श्रुतं गत्तसदैयुवानं मृगन्नभेममुपहन्तु मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मीडुष्टमसि वतमसि वोणः सुमना भव परमे वृक्ष आयुधन्निधाय वृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कबद्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पतिरक्षय ऐलवृधा युव्युतः ये तीर्थानि प्रचरन्तु शुकावन्तोऽडिशङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्रासेर्दश दक्षिणा दश प्रतीशेर्दशोदीशे दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुर्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुसुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमो ओभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेष जोयगुं शिवाभिमर्शनः एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव इजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः शान्तिः शान्तिः।
ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः जुम्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे श्रावश्च मे सुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनश्च मे सुक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मेष्टानि च मे पुरोगुं च मे शरीराणि च मे ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे सद्दा च मे जगश्च मे धनं च मे वशश्च मे तुषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भौषश्च मे सुगं च मे सुपदं च म रुद्धं च म रुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मेऽणुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे तुतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयं च मे सुगं च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कुशिश्च मे वृष्टिश्च मे जैत्रञ्च म औद्युद्यञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कोयवाश्च मे अन्नञ्च मे क्षुच मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपत्यञ्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञो न कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्धश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्दश्च मे सोमश्च म इन्दश्च मे सविता च म इन्दश्च मे सरस्वती च म इन्दश्च मे पूषा च म इन्दश्च मे बृहस्पतिश्च म इन्दश्च मे मित्रश्च म इन्दश्च मे वरुणश्च म इन्दश्च मे त्वष्टा च म इन्दश्च मे धाता च म इन्दश्च मे विष्णुश्च म इन्दश्च मे सिनौ च म इन्दश्च मे मरुतश्च म इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च म इन्दश्च मे अन्तरिक्षं च म इन्दश्च मे द्यौश्च म इन्दश्च मे दिशश्च म इन्दश्च मे मूर्धा च म इन्दश्च मे प्रजापतिश्च म इन्दश्च मे आगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेऽधिपतिश्च पागुंसश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्नश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सुषश्च मे शवसाश्च मे ग्रावाणश्च मे स्वरवश्च म उप्रवाश्च मे धिसवणे च मे द्रोणरसश्च मे वायुव्यानि च मे पूतभृश्च म आधवनीयश्च म आग्नेयेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशिताश्च मे वपृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेधश्च मे पृथिवी च मे दितिश्च मे ऋतिश्च मे द्यौश्च मे सक्वरीरङ्गुलयोधिश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रतन्थरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यौः च मे पञ्चविच्च मे पञ्चवी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे
तुर्यविः च मे पष्टवाच्च मे पस्तविः च म उक्षा च मे वसासु रसवश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतागश्रोत्रै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वा यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे शतश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विगुंचतिश्च मे चतुर्विगुंचतिश्च मेऽष्टाविगुंचतिश्च मे द्वात्रिगुंचच्च मे षट्त्रिगुंचच्च मे चत्वारिगुंचच्च मे चतुश्चत्वारिगुंचच्च मेऽष्टाचत्वारिगुंचच्च मे वाजश्च प्रसवश्च पिजश्च चत्वारिगुंचच्च मे शतचत्वारिगुंचच्च मेऽष्टाचत्वारिगुंचच्च मे वाजश्च प्रसवश्च पिजश्च कतश्च शिवश्च मूर्धाशव्यश्च यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्ता मदानि सुगुंसु सद्विश्वे देवासोक्तवाच पृथिवीमातर्मा माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासुगुं शुश्रूषेण्या मनुष्येयभ्यस्तं मा देवा अपन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।